हरि ओम। चतुर्दशोऽध्यायः अथातस्वेदाध्यायं व्याख्यास्यामः इतिहस्माः भगवानात्रेयः। अथस्वेदाः प्रवक्ष्यन्ते यैर्यथावत् प्रयोजितैः स्वेदसाध्याः प्रशाम्यन्ति गदा वातकफात्मकाः। स्नेहपूर्वं प्रयुक्तेन स्वेदेनावजिते निले पुरीशमूत्ररेतांसि न सज्जन्ति कथञ्चन। शुष्काण्यपि हि काष्ठानि स्नेहस्वेदोपपादनैः नमयन्ति यथा न्यायं किं पुनर्जीवितो नरान्। रोगर्तु व्याधितापेक्षो नात्युष्णोति मृदुर्न च द्रव्यवान् कल्पितो देशे स्वेदः कार्यकरो मतः। व्याधौ शीते शरीरे च महान् स्वेदो महाबले दुर्बले दुर्बलः स्वेदो मध्यमे मध्यमोहितः। पातश्लेष्मणि वाते वा कफे वा स्वेद इष्यते। स्निग्धरूक्षस्तथा स्निग्धो रूक्षश्चाप्युपकल्पितः। आमाशयगते वाते कफे पक्वाशयाश्रिते रूक्षपूर्वो हितस्वेदः स्नेहपूर्वस्तथैव च। वृषणौ हृदयं दृष्टि स्वेदयेन्मृदुनैव वा मध्यमं वङ्क्षणौ शेषमङ्गावयवमिष्ठतः। सुशुद्धैर्नक्तकैः पिण्ड्या गोधूमानामतापि वा पद्मोत्पलपलाशैर्वस्वेद्यः संवृत्य चक्षुषी। मुक्तावलीभिः शीताभिः शीतलैर्भाजनैरपि जलार्द्रैर्जलजैर्हस्तैस्विद्यतो हृदयं स्पृशेत्। शीतशूलव्युपरमे स्तम्भगौरवनिग्रहे सञ्जाते मार्दवे स्वेदे स्वेदनाद्विरतिर्मता। पित्तप्रकोपो मूर्छा च शरीरसदनं तृषा दाहः स्वराङ्गदौर्बल्यमतिस्विन्नस्य लक्षणम्। उक्तस्तस्याशितीयेयो ग्रैष्मिकः सर्वशो विधिः सोऽतिस्विन्नस्य कर्तव्यो मधुरस्निग्धशीतलः। कषायमद्यनित्यानां गर्भिण्या रक्तपित्तिनां पित्तिनां सातिसाराणां रूक्षाणां मधुमेहिनां विदग्धभ्रष्टभ्रध्नानां विषमद्यविकारिणां श्रान्तानां नष्टसंज्ञानां स्थूलानां पित्तमेहिनां दृश्यतां क्षुधितानां च क्रुद्धानां शोचतामपि कामल्युदरिणां चैव क्षतानामाढ्यरोगिणां दुर्बलातिविशुष्काणामुपक्षीणौजसां तथा भिषक्तैमिरिकाणां च न स्वेदमवतारयेत्। प्रतिश्याये च कासे च हिक्काश्वासेष्वलाघवे कर्णमन्या शिरः शूले स्वरभेदे गलग्रहे अर्दिते काङ्गसर्वाङ्गपक्षाघाते विनामके कोष्ठानाः विबन्धेषु मूत्राघाते विजृम्भके पार्श्वपृष्ठकटीकुक्षिसङ्ग्रहे गृध्रसीषु च मूत्रकृच्छ्रे महत्वे च मुष्कयोरङ्गमर्दके पादजानूरुजङ्घार्तिसङ्ग्रहेष्व यथावपि खल्लीष्वामेषु शीते च वेपथौ वातकण्ठके सङ्कोचायामशूलेषु स्तम्भगौरवसूक्तिषु सर्वाङ्गेषु विकारेषु स्वेदनं हितमुच्यते। तिलमाशकुलत्थाम्लघृततैलामिशोदनैः पायसैकृशरैर्मांसैः पिण्डस्वेदं प्रयोजयेत्। गोखरोष्ट्रवराहाश्वशकृद्भिः सतुषैर्यवैः सिकतापांशु पाषाणकरीशायासपूटकैः श्लैष्मिकान् स्वेदयेत् पूर्वैर्वातिकान् समुपाचरेत्। द्रव्याण्येतानि शस्यन्ते यथा स्वं प्रस्तरेष्वपि भूग्रहेषु च जेन्ताकेषूष्णगर्भग्रहेषु च विधूमाङ्गारतप्तेषु स्वभ्यक्तः स्विद्यते सुखम्।
ग्राम्यानूपौदकं मांसं पयोबस्तशिरस्तथा वराहमद्यपित्तास्रक्स्नेहवत्तिलतण्डुलाः इत्येतानि समुत्क्वाथ्य नाडी स्वेदं प्रयोजयेत्। देशकालविभागज्ञो युक्त्यपेक्षोऽभिषक्तमः वारुणामृतकेरण्डशिग्रुमूलकसर्षपैः वासावंशकरञ्जार्कपत्रैरश्मन्तकस्य च शोभाञ्जनकसैरेयमालतीसुरसार्जकैः पत्रैरुत्क्वाथ्यसलिलं नाडी स्वेदं प्रयोजयेत्। भूतिका पञ्चमूलाभ्यां सुरयाददिमस्तुना मूत्रैरम्लैश्च सस्नेहैर्नाडी स्वेदं प्रयोजयेत्। एत एव च निर्यूहाः प्रयोज्या जलकोष्ठके स्वेदनार्थं घृतक्षीरतैलकोष्ठांश्च कारयेत्। गोधूमशकलैश्चूर्णैर्यवानामम्लसंयुतैः सस्नेहकिण्वलवणैरुपनाः प्रशस्यते। गन्धैः सुरायाः किण्वेन जीवन्त्या शतपुष्पया उमया कुष्ठतैलाभ्यां युक्तया चोपनाहयेत्। चर्मभिश्चोपनद्धव्यः सलोमभिरपूतिभिः उष्णवीर्यैरलाभेतु कौशेयविकषाटकैः। रात्रौ बद्धं दिवा मुञ्चेन्मुञ्चेद्रात्रौ दिवाकृतम् विदाहपरिहारार्थं स्यात्प्रकर्षस्तु शीतले। संकरः प्रस्तरो नाडी परिषेकोऽवगाहनम् जेन्ताकोष्मघनः कर्षुः कुटीभूकुम्भिकैव च कूपो होलाक इत्येते स्वेदयन्ति त्रयोदश। तान् यथावत् प्रवक्ष्यामि सर्वानेवानुपूर्वशः। तत्र वस्त्रान्तरितैरवस्त्रान्तरितैर्वा पिण्डैर्यथोक्तैरुपस्वेदनं संकरस्वेद इति विद्यात्। शूकशमीधान्यपुलाकानां वेषवारपायसकृशरोत्कारिकादीनां वा प्रस्तरे कौशेयाविकोत्तरप्रच्छदे पञ्चाङ्गुलोरूपकार्कपत्रप्रच्छदे वा स्वभ्यक्तसर्वगात्रस्य शयानस्योपस्वेदनं प्रस्तरस्वेद इति विद्यात्। स्वेदनद्रव्याणां पुनर्मूलफलपत्रशृङ्गादीनां मृगशकुनपिशितशिरस्पदादीनामुष्णस्वभावानां वा यथार्हमम्ललवणस्नेहोपसंहितानां मूत्रक्षीरादीनां वा कुम्भ्यां बाष्पमनुद्वमन्त्यामुत्क्वथितानां नाड्या शरेषिका वंशदलकरञ्जार्कपत्राण्यतमकृतया गजाग्रहस्तसंस्थानया व्यामदीर्घया व्यामार्धदीर्घया वा व्यामचतुर्भागाष्टभागमूलाग्रपरिणाः स्रोतसा सर्वतो वातहरपत्रसंवृताच्छिद्रया द्विस्त्रिर्वा विनामितया वातहरसिद्धस्नेहाभ्यक्तगात्रो बाष्पमुपहरेत्। बाष्पो ह्यनृजुगामी विहतचण्डवेगस्त्वचमविदहन् सुखं स्वेदयतीति नाडी स्वेदः। वातिकोत्तरवातिकानां पुनर्मूलादीनामुत्क्वातैः सुखोष्णैः कुम्भीर्वर्षणिकाः प्रनाडीर्वा पूरयित्वा यथार्हसिद्धस्नेहाभ्यक्तगात्रं वस्त्रावच्छन्नं परिषेचयेदिति परिषेकः। वातहरोत्क्वाथक्षीरतैलघृतपिशितरसोष्ण सलिलकोष्टकावगाहस्तु यथोक्त एवावगाहः। अथ जेन्ताकं चिकीर्षुर्भूमिं परीक्षेत। तत्र पूर्वस्यां दिश्युत्तरस्यां वा गुणवती प्रशस्ते भूमिभागे कृष्णमधुरमृत्तिके सुवर्णमृत्तिके वा परीवापपुष्करिण्यादीनां जलाशयानामन्यतमस्य कूले दक्षिणे पश्चिमे वा सूपतीर्थे समसुविभक्तभूमिभागे सप्ताष्टौ वा अरत्नीरुपक्रम्योदकात् प्राङ्मुखम् उदङ्मुखं वा अभिमुखतीर्थं कूटागारं कारयेत्। उत्सेदविस्तारतः
परमरत्नेहि षोडश समन्तात् सुव्रतं मृत्कर्मसम्पन्नमनेकवातायनम् अस्य कूटागारस्य अन्तः समन्ततो भित्तिमरत्निविस्तारोत्सेधां पिण्डिकां कारयेदाकपाटात् मध्ये च अस्य कूटागारस्य चतुष्किष्कुमात्रं पुरुषप्रमाणं मृण्मयं कन्दुसंस्थानं बहुसूक्ष्मच्छिद्रमङ्गारकोष्टकस्तम्भं सपिधानं कारयेत् तं च खादिराणामाश्वकर्णादीनां वा काष्ठानां पूरयित्वा प्रदीपयेत् स यदा जानीयात् साधुदग्धानि काष्ठानि गतधूमान्यवतप्तं च केवलमग्निना तदग्निग्रहं स्वेदयोग्येन चोष्मणा युक्तमिति तत्रेनं पुरुषं वातहराभ्यक्तगात्रं वस्त्रावच्छन्नं प्रवेशयेत् प्रवेशयंश्चेनमनुशिष्यात् सौम्य प्रविश कल्याणायारोग्याय चेति प्रविश्य च एनां पिण्डिकामधिरुह्य पार्श्वापरपार्श्वाभ्यां यथा सुखं शयीताः न च त्वया स्वेदमूर्च्छापरीतेनापि सता पिण्डिकेशा विमोक्तव्या अप्राणोच्छ्वासात् भृश्यमानो ह्यतः पिण्डिवकावकाशाद्वारमनधिगच्छन् स्वेदमूर्च्छापरीततया सद्यः प्राणाज्जह्याः तस्मात् पिण्डिकामेनां न कथञ्चन मुञ्चेताः त्वं यदा जानीयाः विगताभिष्यन्दमात्मानं सम्यक् प्रसृतस्वेदपिच्छं सर्वस्रोतो विमुक्तं लघूभूतमपगतविबन्धस्तम्भसुप्तिवेदनागौरवमिति ततस्तां पिण्डिकामनुसरन् द्वारं प्रपद्येताः निष्क्रम्य च न सहसा चक्षुषोः परिपालनार्थं शीतोदकमुपस्पृश्येताः अपगतसन्तापक्लमस्तु मुहूर्तात् सुखोष्णेन वारिणा यथा न्यायं परिषिक्तोष्णीयाः इति जेन्ताकस्वेदः शयानस्य प्रमाणेन घनामश्ममयीं शिलां तापयित्वा मारुतग्नैर्दारुभिः सम्प्रदीपितैः व्यपोज्ञः सर्वानङ्गारान् प्रोक्ष्य चैवोष्णवारिणा तां शिलामथ कुर्वीत कौशेयविकसंस्तराम् तस्यां स्वभ्यक्तसर्वाङ्गः स्वपन् स्विद्यति ना सुखम् कौरवाजिनकौशेयप्रावाराद्यैः सुसंवृतः इत्युक्तो अश्मघनस्वेदः कर्षूस्वेदः प्रवक्ष्यते खानयेच्छयनास्यादः कर्षूं स्थानविभागवित् दीप्तैरधूमैरङ्गारैस्तां कर्षूं पूरयेत्ततः तस्यामुपरि शय्यायां स्वपन् स्विद्यति ना सुखम् अनत्युत्सेधविस्तारां वृत्ताकारमलोचनां घनभित्तिं कुटीं कृत्वा कुष्ठाद्यैः सम्प्रलेपयेत् कुटीमध्येऽभिषक्षय्यां स्वास्तीर्णामुपकल्पयेत् प्रावाराजिनकौशेयकुथकम्बलगोलकैः हसन्तिकाभिरङ्गारपूर्णाभिस्तां च सर्वशः परिवार्यान्तरारोहेदभ्यक्तः स्विद्यते सुखं ययेवाश्मघनस्वेदविधिर्भूमौ स एव तु प्रशस्तायां निवातायां समायामुपदिश्यते कुम्भीं वातहरक्वाथ पूर्णां भूमौ निखानयेत् अर्धभागं त्रिभागं वा शयनं तत्र चोपरि स्थापयेदासनं वापि नातिसान्द्रपरिच्छदम् अथ कुम्भ्यां सुसन्तप्तान् प्रक्षिपेदयसो गुणान् पाषाणान् वोष्मणा तेन तत्स्थः स्विद्यति न सुखं सुसंवृताङ्गस्वव्यक्तस्नेहैरनिलनाशनैः कूपं शयनविस्तारं द्विगुणं चापि वेधतः देशे निवाते शस्ते च कुर्यादन्तः सुमार्जितं
हस्त्यश्वगोखरोष्ठ्राणां करीषैर्दग्धपूरिते स्ववच्छन्नः सुसंस्तीर्णे भ्यक्तस्विद्यति नासुखम् धीतिकां तु करीषाणां यथोक्तानां प्रदीपयेत् शयनान्तः प्रमाणेन शय्यामुपरि तत्र च सुदग्धायां विधूमायां यथोक्तामुपकल्पयेत् स्ववच्छन्नस्वपंस्तत्राभ्यक्तस्विद्यति नासुखम् होलाकस्वेद इत्येष सुखः प्रोक्तो महर्षिणा इति त्रयोदशविधस्वेदोऽग्निगुणसंश्रयः व्यायाम उष्णसदनं गुरुप्रावरणं क्षुधा बहुपानं वयक्रोधावुपानाहाहवातपाः स्वेदयन्ति दशैतानि नरमग्निगुणादृते इत्युक्तो द्विविधः स्वेदः संयुक्तोऽग्निगुणैर्न च एकाङ्गसर्वाङ्गगतस्निग्धो रूक्षस्तथैव च इत्येतत्त्रिविधं द्वन्द्वं स्वेदमुद्दिश्य कीर्तितं स्निग्धस्वेदैरुपक्रम्यस्विन्नः पत्याशनो भवेत् तदह स्विन्नगात्रस्तु व्यायामं वर्जयेन्नरः तत्र श्लोकाः स्वेदो यथा कार्यकरो हितो येभ्यश्च यद्विधः यत्र देशे यथा योग्यो देशो रक्ष्यश्च यो यथा स्विन्नातिस्विन्नरूपाणि तथातिस्विन्नभेषजम् अस्वेद्यास्वेद्ययोग्याश्च स्वेदद्रव्याणि कल्पना त्रयोदशविधः स्वेदो विना दशविधोऽग्निना सङ्ग्रहेण च षट् स्वेदा स्वेदाध्याये निदर्शिताः स्वेदाधिकारे यद्वाच्यमुक्तमेतन्महर्षिणा शिष्यैस्तु प्रतिपत्तव्यमुपदेष्टा पुनर्वसुः इत्यग्निवेशकृते तन्त्रे चरकप्रतिसंस्कृते श्लोकस्थाने स्वेदाध्यायो नाम चतुर्दशोऽध्यायः हरिः ॐ।